कर्नाटके विधानसभा निर्वाचनेभ्यः प्रधानमंत्री नरेंद्र मोदी अद्य तिस्रः जनसभाः समाचरिष्यति। चित्रदुर्गे होस्पेट सिंधापुर स्थलेषु नैर्वाचनिक जनसभाः संबोधयिष्यति। कलबुर्गी स्थले च प्रधानमंत्री एकां पथ प्रदर्शनीं समाचरिष्यति। कर्नाटके निर्वाचन प्रचारक्रमे अद्य गृहमंत्री अमित शाह अपि करिष्यति प्रचारम्। भाजपा प्रत्याशिभ्यः च जनसमर्थनं याचिष्यते। तत्रैव कांग्रेस जेडीएस दले समित्य समेषां दलानां वरिष्ठ प्रचारकाः अपि सजवं प्रचारं कुर्वन्तः सन्ति। केन्द्रीय वित्तमंत्री पदासीना निर्मला सीतारमणः अद्य कोरिया गणराज्यस्य यात्रायै प्रस्थास्यति। तत्र आयोक्ष्यमाणे एशिया विकासाधिकोषस्य निदेशकमण्डलस्य 650वें वार्षिकोपवेशने भारतीय प्रतिनिधिमण्डलस्य नेतृत्वं करिष्यति। रक्षामन्त्रिणः राजनाथ सिंहस्य मालदीव यात्रायाः अद्य द्वितीयं दिनम्। मालेस्थले मालदीव देशस्य राष्ट्रपतिना इब्राहिम सालेह इत्यमुना समं मेलनं करिष्यति। मालदीव देशस्य राष्ट्रीय रक्षाबलेभ्यः उपहारं च प्रदास्यति। मालदीव देशे प्रचाल्यमानानां परियोजना स्थलानां भ्रमणेन सममेव प्रवासी भारतीयैः सह संवादम् अपि करिष्यति। ऋतु विज्ञान विभागेन देशस्य अधिकांश भागेषु सघन वर्षावायोः संचेतना प्रसारिता अस्ति। जम्मू कश्मीर हिमाचल उत्तराखण्डेभ्यः एषा संचेतना प्रसारिता। तावत् वृष्टिकारणेन दिल्लीं समेत्य निकटवर्तिषु क्षेत्रेषु तापमाने अल्पता। क्रीडावार्तासु ऐषमः आईबीए मेन्स इति विश्व मुष्टामुष्टि स्पर्धायां मोहम्मद हुसामुद्दीनः जयेन समं भारतीयाभियानं समारब्धवान्। अद्य आशीष चौधरी अथ हर्ष चौधरी खेलिष्यत स्वीयाः स्पर्धाः। अपि च इंडियन प्रीमियर लीग क्रिकेट स्पर्धा मालिकायां रॉयल चैलेंजर्स बेंगलोर दलेन लखनऊ सुपर जायंट्स दलम 18 धावनांकैः पराजितम्। स्पर्धायां अद्य गुजरात टाइटंस दिल्ली कैपिटल्स दलयोः मध्ये भविष्यति क्रीडा। अभिवादे अहमस्मि मुकुलः द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे अथ वार्ताः विस्तरेण। कर्नाटके विधानसभा निर्वाचनेभ्यः प्राक् राजनीतिक गतिविधयः तीव्रीभूताः। राज्ये मे मासस्य दशम्यां तिथौ मतदानानि आयोक्ष्यन्ति। प्रधानमंत्री नरेन्द्र मोदी अद्य राज्ये तिस्रः जनसभाः एकां च पथ प्रदर्शनीं समाचरिष्यति। प्रधानमंत्री मोदी चित्रदुर्गे होस्पेट सिंधानुर स्थलेषु नैर्वाचनिक जनसभाः संबोधयिष्यति। प्रधानमन्त्रिणा मोदिना प्रथमा जनसभा प्रातः 11 चित्रदुर्गे समारप्स्यते। तत्रैव प्रधानमंत्री हॉस्पिट स्थले मध्याह्ने 1 तदनन्तरं च प्रायः 3 सिंधानुर स्थले जनसभां संबोधयिष्यति। ततः प्रधानमंत्री कलबुर्गी स्थले पथ प्रदर्शनीं समाचरिष्यति। कर्नाटके विधानसभा निर्वाचनाय प्रचारः अन्तिमे चरणे अस्ति। सर्वाणि अपि राजनीतिक दलानि यथाशक्ति प्रचारे संलग्नानि सन्ति। गृहमंत्री अथ वरिष्ठ भाजपा नेता अमित शाह अद्य वरुणा विधानसभासनाय सुतुरु चामराज नगरयोः कोलेगले निर्वाचन जनसभाः संबोधयिष्यति। एतत् अतिरिच्य गृहमंत्री तत्र बेंगलुरु नगरस्य बीटीएम लेआउट स्थले पथ प्रदर्शनीं समाचरिष्यति। तत्रैव कांग्रेस दलस्य वरिष्ठ नेता राहुल गांधी अपि अद्य कर्नाटके निर्वाचन प्रचारं करिष्यति। अन्यानि दलानि अपि तत्र प्रचारे रतानि सन्ति। केन्द्रीय वित्तमंत्री पदासीना निर्मला सीतारमणः अद्य कोरिया गणराज्यस्य यात्रायै प्रस्थास्यति। वित्तमंत्री तत्र आयोक्ष्यमाणे एशिया विकासाधिकोषस्य निदेशकमण्डलस्य 650वें वार्षिकोपवेशने भारतीय प्रतिनिधिमण्डलस्य नेतृत्वं करिष्यति। अत्र उपवेशने एशिया विकास अधिकोषस्य सदस्य देशानां आधिकारिक प्रतिनिधिमण्डलस्य पर्यवेक्षकस्य प्रशासनेतर पक्षस्य नागरिक समाज संघटनस्य अथ संचार वित्तीय संस्थानानां समवायाः सम्मिलिताः भविष्यन्ति। अत्रांतरे वित्तमंत्री विभिन्न देशैः अथ अन्ताराष्ट्रीय संघटनैः समं द्विपक्षीय संवादम् अपि करिष्यति।
वित्तमन्त्रिणः सामुदायिक प्रवासीभिः समं चर्चायाः कार्यक्रमः अपि अस्ति। रक्षामन्त्री राजनाथसिंहः त्रिदिनात्मिकायां मालदीव यात्रायाम् अस्ति। यदा राजनाथसिंहः मालदीवं सम्प्राप्तवान् तदा मालदीवस्य रक्षामन्त्रीपदासीना मारिया अहमद दीदी इत्येषा तस्य स्वागतं विहितवती। यः रक्षामन्त्री राजनाथसिंहः मारिया अहमद दीदी इत्येतया सह विदेशप्रकरणानां मन्त्रिणा अब्दुल्ला शाहिद इत्येतेन सह च वार्तां कृतवान्। स्वयात्रावधौ रक्षामन्त्री राजनाथसिंहः मालदीवस्य परियोजनास्थलानां यात्रां करिष्यति अथ प्रवासीभारतीयैः सह वार्ताम् अपि करिष्यति। आर्थिक दृशा तोषदा सूचना समायाता। वस्तु सेवा कर राजस्व संग्रहे ऐतिहासिकी वृद्धि समंकिता। अप्रैल मासे वस्तु सेवा कर संग्रह 1.87 लक्ष कोटि मितः आसीत्। एतद्धि वस्तु सेवा कर प्रवर्तनानन्तरं प्रथमं तावत् सर्वाधिकः संग्रह अस्ति। वित्त मंत्रालयेन सोमवासरे प्रकाशिते एकस्मिन् वक्तव्ये एषा सूचना प्रकाशिता अस्ति। अवधेयं यत् गतवर्षे अप्रैल मासे वस्तु सेवा कर संग्रह 1.67 लक्ष कोटि मूल्यात्मकः आसीत्। इत्थं गतवर्षापेक्षया ऐषमः अप्रैल मासे राजस्व संग्रह 12% मितः अधिकः अस्ति। प्रधानमंत्री मोदी वस्तु सेवा कर संग्रहे ऐतिहासिकीं वृद्धिम् अवलम्ब्य प्रसन्नताम् अभिव्यक्तवान्। सः ट्वीट संदेश माध्यमेन उक्तवान् यत् भारतीय अर्थव्यवस्थायै महती मोदावहा सूचना अस्ति। करदरेषु सत्यामपि अल्पतायां विवर्धमानः करसंग्रह सफलता द्योतकः अस्ति यत् वस्तु सेवा कर संग्रहेण एकीकरणम् अथ अनुपालनम् कथमिव विवर्धितः अस्ति। उत्तर प्रदेशस्य गाजीपुरस्य लोकसभा सांसदस्य अफजल अंसारी इत्येतस्य लोकसभा सदस्यता निरस्ता। बसपा सांसदाय अफजल अंसारी इत्येतस्मै 16 वर्षाणां पूर्वं दुरापादिते प्रकरणे 4 वर्षात्मकः कारावासदण्डः श्रावितः आसीत् येन तस्य लोकसभा सदस्यता निरस्ता। सहैव अफजल अंसारी इत्येतस्मै 1,00,000 रूप्यकाणां दण्डः अपि प्रदत्तः। एतदतिरिच्य तस्य भ्रात्रे मुख्तार अंसारी इत्येतस्मै अपि 10 वर्षाणां कारावासदण्डः श्रावितः आसीत्। ध्येयमिदं यत् अफजल अंसारी इत्येतं विरुध्य 16 वर्षाणां पूर्वं दुरापादितं कृष्णानन्दराय हत्याप्रकरणं रुङ्गटा अपहरणप्रकरणं च अवलम्ब्य 4 वर्षाणां कारावासदण्डः श्रावितः आसीत्। ऋतुविभागेन देशस्य अधिकक्षेत्रेषु आगामि कतिपय दिवसेभ्यः वर्षायाः तीव्रवायोः च संचेतना प्रसारिता। देशस्य उत्तरपूर्वी मध्यपूर्वी दक्षिणपूर्वी क्षेत्रेषु आगामि कतिपय दिवसेभ्यः झंझावातस्य हिमखण्डवृष्टेः च अनुमानम् अस्ति। ऋतुविभागेन देशस्य प्रमुखक्षेत्रेषु व्यापकवृष्टिं झंझावातं च अभिलक्ष्य संचेतना प्रसारिता अस्ति। देशे अद्य महाराष्ट्रं कर्णाटकस्य तटीयक्षेत्रं च विहाय सर्वेषु क्षेत्रेषु वृष्टिः भवितुं शक्नोति। ऋतुविभागेन अद्य जम्मू कश्मीर हिमाचलप्रदेश उत्तराखण्ड उत्तरप्रदेश मध्यप्रदेश छत्तीसगढ़ ओडिशा आंध्रप्रदेश तेलंगाना तमिलनाडु राज्येभ्यः ऑरेंज अलर्ट इति नारंगवर्णीया संचेतना प्रसारिता। भारतीय ऋतु विभागस्य वरिष्ठ वैज्ञानिकः डॉक्टर नरेश कुमारः उक्तवान् यत् आगामि त्रिदिवसेभ्यः सकले उत्तर पश्चिम भारते वृष्टिः प्रचलिष्यति। कावेरी इत्यभियानान्तर्गतं हिंसाग्रस्तात् सूडानतः भारतीयानां सुरक्षितं स्वदेशे प्रत्यागमनं प्रवर्तमानम् अस्ति। अभियानस्य अन्तर्गतं साम्प्रतं यावत् 24,00,000 भारतीयाः सुरक्षितं ततः स्वदेशं सम्प्रापिताः। अत्रैव क्रमे जिद्दातः 68,00,000 भारतीयान् समादाय एकं विमानं कोच्चिनगरं सम्प्राप्तवत्। विदेशमन्त्रालयस्य अनुसारं प्रायः 3,000 भारतीयाः सूडानतः निर्गतवन्तः। पोर्ट सूडानतः 35,00,000 भारतीयान् आदाय IAFC-130J इति विमानं जिद्दास्थलाय सम्प्रेषितम्। अग्रिमवर्षाय पद्मपुरस्कारेभ्यः अन्तर्जालमाध्यमेन नामाङ्कनप्रक्रिया प्रारब्धा। अभ्यर्थिनः सेप्टेम्बर् मासस्य 15 दिनाङ्कं यावत् नामाङ्कनं कर्तुं शक्नुवन्ति। गृहमन्त्रालयेन प्रतिपादितम् अस्ति पद्मपुरस्कारेभ्यः नामाङ्कानि राष्ट्रियपुरस्कारवेब्फलके awards.gov.in इत्यत्र अन्तर्जालमाध्यमेन प्राप्तानि भविष्यन्ति।
पुरस्काराणां घोषणा तावत् अग्रिमे वर्षे गणतंत्र दिवसावसरे करिष्यति। ध्येयं यत् पद्म पुरस्काराः अर्थात् पद्म विभूषणं पद्म भूषणं अथ पद्मश्रीति देशस्य सर्वोच्च नागरिक पुरस्कारेषु अस्ति। गतशताब्द्याः चतुःपञ्चाशत्तमे वर्षे स्थापितानां एतेषां पुरस्काराणां घोषणा प्रतिवर्षं गणतंत्र दिवसावसरे विधीयते। पुरस्काराणां अंतर्गतं साहित्य शिक्षा खेल चिकित्सा समाज सेवा विज्ञान अभियांत्रिकी लोक कार्य नागरिक सेवा व्यापार उद्योगादिषु क्षेत्रेषु विहिताय उत्कृष्ट कार्याय सम्माननं प्रदीयते। समे एव नागरिकाः कस्यापि पंथ व्यवसायेन वा भवेयुः अधिकारिणः भवन्तु। ताशकंदे अनुवर्तमाना अस्ति ऐषमः आईबीए मेंस इति विश्व मुष्टामुष्टि स्पर्धा। तत्र स्पर्धायां भारतीयः मुष्टामुष्टि क्रीडकः मोहम्मद हुसामुद्दीनः जयेन समं क्रीडाभियानं समारब्धवान्। अद्य आशीष चौधरी अथ हर्ष चौधरी स्वीयाः प्रथम स्पर्धाः खेलिष्यतः। इंडियन प्रीमियर लीग क्रिकेट स्पर्धा मालिकायां रॉयल चैलेंजर्स बेंगलुरु दलेन लखनऊ सुपर जायंट्स दलं 18 धावनांकैः पराजितम्। आरसीबी दलेन पूर्वं क्रीडता विंशति क्षेपचक्रेषु 26.1 धावनांकाः निर्मिताः। एतत् वार्ता संस्करणं अधुना संपद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मंगलं भूयात्।